नमस्कारः, स्वागतम् अत्र भवतां सर्वेषाम् अस्मिन् संस्कृतवार्ता प्रसारणे। अहमस्मि सुनील जोशी। सम्प्रति अद्यतनवार्ताः। केन्द्रप्रशासनेन कृषकाणां लाभार्थं दूरगामि निर्णयाः आकलिताः। सकलेषु उर्वरकसंयन्त्रेषु यूरिया उत्पादन संवर्धनाय वातेः क्रमिक सम्भाजनाय केन्द्रेण निर्णीतम्। सममेव बरौनी गोरखपुर स्थलीयोर्वरकसंयन्त्रयोः पुनः प्रवर्तनाय अपि केन्द्रप्रशासनेन निर्णीतम्। पूर्वीय भारते प्रणालीबद्धवातेः आपूरणाय जगदीशपुर हल्दिया नगरयोः मध्ये 2000 किलोमीटर विस्तीर्णां वातिप्रणालिकां निर्मातुमपि केन्द्रीय मन्त्रिपरिषदा अविसम्मतम्। अमुना हि एककोटि परिवाराः लाभम् अवाप्स्यन्ति। केन्द्रीय मन्त्रिपरिषदा भूम्यधिग्रहण सम्बन्धिनीम् अध्यादेशं नवसंख्याक संशोधन समावेश पूर्वकं पुनः प्रवर्तयितुम् अभिशंसायै निर्णीतम्। इमानि संशोधनानि विगतमासे लोकसभायाम् अभिसम्मत विधेयकस्य अंगभूतानि सन्ति। विधेयकमेतत् वर्तमानमासे पञ्चमदिनांकात् प्राक् राज्यसभायाः अभिस्वीकृतिं नाधिगमिष्यन्ति। अतश्च मन्त्रिपरिषदः सम्मेलने एतदर्थं निर्णीतम्। सम्प्रति अभिशंसेयं राष्ट्रपतये प्रेषयिष्यते। असौ च अध्यादेशममुं पुनः प्रवर्तयिष्यति इत्याकल्प्यते। प्राक्तनाध्यादेशः वर्तमानमासे पञ्चमदिनं यावदेव प्रभावकः। राष्ट्रपतिना प्रणवमुखर्जी महाभागेन नातिचिरं पद्मपारितोषिकेः बहुमानितेषु सम्मान्यजनेषु संस्कृतविद्वान् डाक्टर् डेविड् फ्रौली अन्यतमः। असौ हि पद्मभूषणबहुमानेन सभाजितः। तेन सह अस्मदीया वार्ताहरा ज्योतिः संवादं साधितवती। विवरणं चैतत्। आधुनिक परिप्रेक्ष्य वेदानां का प्रासंगिकता इति विषयम् अधिकृत्य किञ्चित् अवबोधयतु। मानविकी विषयाणां पुरातनस्य बृहत्तमस्य अद्भुतस्य चाध्यात्मिकनिधेः प्रतिनिधिभूता ग्रन्थाः वेदा एव। परम्पराणां प्राचीनभाषाणां संस्कृतेः धर्मस्य च मूलमाधारः संस्कृतमेव। संस्कृतस्य चाधारः ऋग्वेदः, तदध्ययनं तत्संस्कृतिश्च। छायाङ्कनकारेण मल्केतसिंहेन वार्ताहरेण ऋषिराजपाठकेन च सह अहं ज्योतिः, संस्कृतवार्ता, डीडी न्यूज, नवदिल्ली। जम्मू कश्मीर राज्ये आगामी चतुर्विंशति होरावधौ पुनरपि वृष्टेः आशंकाम् अनुसृत्य सर्वं सुव्यवस्थितम्। ऋतुविज्ञान विभागेन तत्र अवधावस्मिन् अल्पतः मध्यम मात्रिक वृष्टिः कुत्रचिच्च हिमपातः अनुमानितौ। प्रशासनेन पर्वततलक्षेत्रेषु जलपूराशंकितेषु च अधोवर्तिक्षेत्रेषु निवसन्तो लोकाः सावधानतायै प्रतिबोधिताः। अत्रान्तरे केन्द्रेणापि अविरतं तत्रत्या स्थितिः अनुवीक्ष्यते। राज्यस्य स्थितेः आकलनाय गतेन केन्द्रीयमन्त्रिणा मुख्तार अब्बास नकवी महाभागेन प्रधानमन्त्रिणे स्वीय विवरणं समर्पितम्। केन्द्रेण च स्थिति नियमनार्थं सर्वविधसाहाय्यम् आश्वासितम्। यमनदेशे निरुद्धाः सार्धत्रिंशत् प्रायाः भारतीय नागरिकाः गतरात्रौ भारतीय नौ पोतेन एकेन तद्देशान् निस्सारिताः। INS सुमित्र इति पोतेन इमे जनाः प्रतिवेशी जिबुटी स्थलं प्रापिताः। यमनदेशे संघर्षे प्रवर्धमाने सति भारत शासनेन 4000 प्रायाणां भारतीय नागरिकाणां ततो निस्सारणाय व्यापकाभियानं प्रवर्त्यते। अनेन सहैव सम्पन्नता माप्नोति संस्कृतवार्ता प्रसारणमेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत् तावत् शुभं मङ्गलम्।